नमो नमः। सम्यक् खलोः 340 प्रसङ्गस्य सुस्वागतम्। अद्य श्रवणमासस्य शुक्लपक्षद्वितीया। अद्य केचन नूतनजनाः अपि आगच्छन्ति, अतः यदि नमिता महोदय, यज्ञेश महोदय, भवन्तौ एकमेकं कृत्वा किञ्चित् स्वपरिचयं दातुं शक्नुमः चेत् सम्यक् भवति। कः प्रथमं गन्तुम् इच्छति? अस्तु, नमिता महोदय। मम नाम नमिता। अहं विन्यासिनी अस्मि। विन्यासिनी अर्थात् डिज़ैनर्, ग्राफिक् ओ डिज़ैनर्। अहं बेङ्गळूरु मध्ये वसामि। अहं बेङ्गळूरु एव आफीस् कार्यं करोमि। ओ स्वपरिचयः अस्ति। धन्योऽस्मि, धन्यवादः। धन्योऽस्मि। यज्ञेश महोदय, भवान् अधुना वक्तुं शक्नोति वा? आमाम्। नमो नमः। नमो नमः। मम नाम यज्ञेशः अस्मि। अहं न्यूजर्सी मध्ये वसामि। अस्तु। अहं काम्प्यूटर् इंजिनियर् अस्मि। इंजिनियर् इत्युक्ते तन्त्रज्ञ। कस्मिन् तन्त्रज्ञ। स्थाने तन्त्रज्ञ? You mean company? I missed the उपसर्ग। अहं न्यूजर्सी मध्ये वसामि। न engineer, what engineer? सङ्गणकः तन्त्रज्ञ। कंप्यूटर इंजिनियर। ओके, अस्तु अस्तु। ओके, अस्तु अस्तु, अग्रे गच्छामः। धन्योऽस्मि यज्ञेश महोदय। कार्यसूच्याम् अद्य के पुनः कोऽपि आगच्छति? एकनिमिषम्। अस्तु, नमो नमः वर्षिता महोदय। नमो नमः महोदय। ओ, अद्य वीडियो ऑन नमो नमः वर्षिता। नमो नमः भगिनी, कथमस्ति भवती? बहु दिनं भविष्यति न? हाँ, बहुदिनम् अभवत्। अभवत्। नमस्ते नमिता भगिनी। नमस्ते नमस्ते। काव्या भगिनी नमस्ते। यज्ञेश महोदय नमस्ते। नमस्ते। अस्तु, अधुना एव आरम्भं वयं कुर्मः। वर्षिता महोदय, कार्यसूच्यां चित्रस्य वर्णनं कुरु अस्ति। तदनन्तरम् अग्रे किं भविष्यति स्थाने काव्यमहोदय अपि आगतवती, अतः सा एव प्रथमं वयं सर्वं प्रयासं कुर्मः। तदनन्तरं काव्यमहोदय अपि स्पर्धायां किं प्रेषितवती इति सा प्रस्तुतिं कर्तुं शक्नोति। नमिता महोदय, भवती अपि कथा वक्तुं शक्नोति वा? किम् इत्युक्ते किमर्थम् इत्युक्ते श्रीकान्त् महोदय न आगतवान्, अतः। ओके ओके, आम् आम्, अहम् इच्छामि कथां वक्तुं। तदनन्तरं वर्षिता महोदय कथा वदिष्यति। तदनन्तरं सीमा महोदय प्रायशः न आगन्तुं शक्नोति, अतः तद्वयं निष्कास्य प्रहेलिका एकं वयं प्रयासं कुर्मः। एषा प्रहेलिका श्रीकान्त् महोदयेन न रचितम्। एतत् अहं जालतन्त्रे मया प्राप्तम्। अस्तु, तदनन्तरं सम्भाषण अभ्यासः। एकः प्रश्नः अस्ति, एकमेकं कृत्वा वयं उत्तरं
गातुं प्रयासं कुर्मः। अस्तु, चित्रस्य वर्णनं कुरु। एकं चित्रं चिनोतु, तस्मिन् विषये 3 वाक्यानि रचयित्वा अन्यजनान् अवसरं परिणामयतु अथवा समर्पयतु। यज्ञेश महोदय, अवगतं खलु? आम्। ओके। अहं किमर्थं पृच्छामि चेत् अहं न जानामि भवान् कस्मिन् स्थाने अस्ति संस्कृतस्य वार्तालापविषये, अतः यु आर् फ्लुएण्ट् नास्ति। बट यु आर् एबल टू अंडरस्टैंड? आम्। Okay, you'll be able to try the 3 sentences formation? Yeah, I will try. Okay. I'll come to you last. Okay. Okay. वर्षिता महोदय, एकं चित्रं चिनोतु, 3 वाक्यानि रचयतु। अस्तु। शालाकक्षा तरगति। अस्तु, तृतीयचित्रम्। अस्तु, तृतीयचित्रं। कक्षायां परीक्षां प्रचलन् अस्ति। तत्र विद्यार्थिनः परीक्षार्थं लिखितवन्तः, लिखन्ति। एकः शिक्षकः परिशीलनं करोति। एतत् सर्वम् एकं वाक्यं वा? अस्तु, अस्तु, ओके, ओके। अग्रे कः? नमिता महोदय। अहं द्वितीयं चित्रं चिनोमि। अस्तु। ओके। खगाः वृक्षस्य अधे वर्तन्ते। एकः कुक्कुरः खगान् पृष्ठे धावति। तत्र एका महिला अस्ति, परन्तु सा कुक्कुरं दृष्ट्वा न भयभीतं न भवति। धन्योऽस्मि नमिता महोदय। उत्तमम्। अग्रे कः? मालती महोदय। अहमपि द्वितीयचित्रं चिनोमि। अस्तु। चित्रमध्ये एकः विशालवृक्षः अस्ति। वृक्षस्य समीपे एका वृद्धा अस्ति। वृद्धा दिनं कपोताः धान्यं ददाति। That is my money. What? समीचीनमेव। ओके। शुनकः अपि धान्यम् इच्छति। Because of that, what to say? It is chasing away the kapotah. Oh, okay. Okay, that's a complicated one. Yeah. Chasing and all too complicated. No, but let's try. Dhanyam ichchati. That is why means reason. Okay, so anudhavanam is chasing. अथवा अनुसरणं। Anusaranam is follow. Anusaranam is follow. Anudhavanam seems to be chasing. This I'm saying based on the dictionary. अनुधावनं बहु उत्तमम्। अतः शुनकः कपोताः अनुधावनं कर्तुम् इच्छति। कपोतान् कर्तुम् इच्छति। कपोतान् is plural, is it? No, द्वितीय
sorry, द्वितीय विभक्ति and then बहुवचन बहुवचन. Okay. Kapotan. Anu. What is it? अनुधावनं करोति. अनुधावनं करोति. धन्यवादः. धन्योऽस्मि. I learnt a new word, अनुधावनम्. Okay. अग्रे कः? काव्या महोदय? आम्, अहं प्रथमचित्रस्य उपरि वदिष्यामि. अस्तु. अस्मिन् चित्रे एका महिला तथा एकः पुरुषः अस्ति. ते कोऽपि दृष्टितम् अस्ति. तत् वाक्यं सम्यक् अस्ति वा? दूरदर्शनं एव चिन्तयतु. दूरदर्शनं मध्ये कोऽपि चलनचित्रं प्रायशः दृष्टितम् अस्ति. ते बहु सन्तोषेण तत् दृष्टितम् अस्ति. तावदेव, 3 अभवत्. यज्ञेश महोदय, अधुना प्रयासं कर्तुं शक्नोति वा भवान्? आम्, अहं द्वितीय वा तृतीय वा? तृतीय. अस्तु, तृतीयचित्रं चिन्वतु. एकः कक्षः अस्ति. एका कक्षामध्ये एका कक्षा अस्ति. कक्षामध्ये कृष्णफलकम् अस्ति. अस्तु. घटीः 10 निमिषः अधिक 8 अस्मि. अस्तु. कक्षामध्ये चत्वारः छात्राः सन्ति. सम्यक् महोदय, समीचीनम्. अस्तु, अग्रे गच्छामः. अग्रे किं भविष्यति? अत्र सम्यक् खलु समूहे बहु अहं चिन्तितवान् बहु जनाः अवसरः स्वीकर्तुम् इच्छन्ति इति, परन्तु अधिकजनाः समूहस्य बहिः एव स्पर्धायां भागं स्वीकुर्मः. अहं पुनः सिचुवेशन् वदामि. त्वं लोकयानस्थाने गृहं गन्तुं बस्यानार्थं प्रतीक्षां करोषि. तव समीपे कश्चन वृद्धः अपि उपविशति. यदा तस्य बस्यानम् आगच्छति सः चिन्तामग्नः यानम् आरूढ्य गच्छति. यस्मिन् स्थाने सः उपविष्टः आसीत् तत्र तेन विस्मृतं स्यूतं दृष्ट्वा त्वम् आह्वयितुं प्रयासं करोषि, परन्तु बस्यानं पूर्वमेव प्रस्थितम्. त्वं केवलं बस्यानस्य संख्या 201 इति जानासि. अग्रे किं भविष्यति? कथा वर्धयतु. वाक्यत्रयं रचयित्वा अन्यजनान् अवसरः समर्पयतु. प्रथमं वयं सर्वम् एकमेकं कृत्वा प्रयासं कुर्मः. तदनन्तरं नमिता महोदय, काव्या महोदय. So I don't want Namita Mode and Kavya Mode to start. Someone else start. Malti Mode? Oh, Seema Mode api agatati. Namo Namah, Seema Mode. Namaste. Namaste. Bhavati agre किं भविष्यति कथा श्रुतवती खलु? श्रुतवती. केवलं संस्कृत संस्कारः एव करोमि अद्य. अस्तु अस्तु. अर्थात् अत्र भागं स्वीकर्तुं न शक्नोति वा? बहिः अस्मि, प्रयत्नं करोमि. बस् यानस्य विषये अन्तर्जालं शोधनं कृत्वा सूचना प्राप्यामि.
तर्हि कोऽपि अन्य मम समीपे अस्ति चेत् तं पृष्ट्वा अपि विवरणं प्राप्नोमि। तावदेव। ओ अस्तु, ओके। मालती महोदय? मालती महोदय? स्यूते अहं पश्यामि। स्यूते कोऽपि धनं न अस्मि। धनं नास्ति। किमपि धनं नास्ति। धनं नास्ति। व्यर्थः इति तत्र निष्कास्य अहं गच्छामि। महोदय श्रूयते वा? हा श्रूयते श्रूयते। किमपि धनं न तु कोऽपि। किमपि धनं नास्ति, अतः अहं श्रुते निष्कासयति। आदर्शः। अस्तु, वर्षिता महोदय। स्यूते निष्कासयति वा श्रुतमेव निष्कासयति वा? किं? स्यूते निष्कासयति वा श्यूतमेव निष्कासयति वा? Do you want to throw? Only the bag. स्यूते अतः। स्यूते इत्युक्ते in the bag. श्यूतम means the bag itself. अस्तु, अहम् एकवारं स्यूतं पश्यामि, स्यूतमध्ये कोऽपि विवरणम् अस्ति वा इति शोधनं करोमि। अस्ति चेत् तस्य फोन् नम्बर् वा दूरवाणीसङ्ख्या वा अथवा विसिटिङ्ग् कार्ड् वा कोऽपि अस्ति चेत्, पुस्तकं वा अस्ति चेत् अहं तन्मध्ये तत् दूरवाणीसङ्ख्या गृहीत्वा दूरवाणीं करिष्यामि। तत्र तत् कृत्वा अहं विवरणं दत्वा कृपया एकवारं मिलित्वा एतत् स्यूतं स्वीकरोतु इति वदिष्यामि। अस्तु, धन्योऽस्मि। यज्ञेश महोदय? This is difficult for me. It's difficult for you. अस्तु, ओके। नमिता महोदय, कथा अधुना? ओके, अहं त्रीणि वाक्यानि। न, सर्वं सम्पूर्णं। See, you had like technically you had 1 month, no? But for these people it's on spot. That's okay. सर्वे स्वागतं। प्लीज कृपया मम कथां शृणोतु। अहम् आरम्भं करोमि। कथायाः शीर्षिका लुप्तस्यूतस्य रहस्यम्। अहम् आरम्भं करोमि अधुना। अहं किञ्चित् समयं स्यूतं दृष्टवती। किं करणीयम् इति चिन्तितवती। अहं स्यूतस्य अन्तः दृष्टवती। किञ्चित् छायाचित्रम् ID अन्वेषितवती। स्यूतस्य अन्तः एका जलकूपिका, उपवस्त्रं, पत्रिका, पुस्तकं च आसन्। अहं पुस्तकम् उद्घाटितवती। पुस्तके राघव इति नाम अपि च सङ्केतः लिखितम्। अहं चिन्तितवती, एतत् स्यूतम् आरक्षकस्य कृते ददामि वा इति। मीन्स् पोलीस्। Shall I give it to the police? परन्तु तत् स्यूतं राघव महोदयस्य समीपे विलम्बेन गच्छति। अतः अहं बस् यानस्य पृष्ठे गमिष्यामि इति निर्धारं कृतवती। अहं श्रीनगरतः त्रिचक्रयानेन गन्तुम् आरम्भं कृतवती। चालकं प्रति उक्तवती, शीघ्रं गच्छ, बस् यानसङ्ख्या 201 अनुसरणं कुरु। त्रिचक्रयानं कत्रिगुप्पेतः जयनगरम् आगतं, परन्तु बस् यानं न दृष्टम्। किञ्चित् अधिकं दूरं गत्वा
कोरमङ्गला समीपे अहं बस् यानं 201 दृष्टवती। त्रिचक्रयानतः अवतीर्य अहं शीघ्रं बस् यानं स्थगितं कृतवती। तस्य अन्ते गत्वा अहम् अन्वेषणं कृतवती, परन्तु सः महोदयः न आसीत्। अहं बस् निर्वाहकं पृष्टवती, सः महोदयः कुत्र? भवान् जानाति वा? निर्वाहकं मीन्स् कंडक्टर। निर्वाहकः उक्तवान्, आम्, सः महोदयः मडिवाळे अवरोहितवान्। सः किञ्चित् चिन्तामग्नः आसीत्, मम स्यूतं विस्मृतवान् इति उक्तवान्। निर्वाहकं प्रति धन्यवादम् उक्त्वा अहं शीघ्रं मडिवाळम् आगतवती। तत्र राघवमहोदयं दृष्टवती च। यदा अहं स्यूतं तस्य कृते दत्तवती तदा सः निश्चिन्तः अभवत्। सः उक्तवान्, नौ देयर इज अ ट्विस्ट, सः उक्तवान्, धन्यवादः पुत्री, एतस्मिन् स्यूते किञ्चित् महत्त्वपूर्णम् अस्ति। सः स्यूतात् पुस्तकं बहिः उत्कर्षितवान्। पुस्तकस्य मध्ये एका महिलायाः छायाचित्रम् आसीत्। छायाचित्रे तस्याः हस्ते बस् यानं 201 चीटिका आसीत्। चीटिका मीन्स् टिकेट्। राघवमहोदयः छायाचित्रं मम कृते दर्शयित्वा उक्तवान्, सः प्रवासः मम भार्यायाः अन्तिमप्रवासः आसीत्। अहं तां स्मरितुं 201 बस् याने प्रतिवर्षम् आगच्छामि। सम्यक्। बहु सम्यक् भगिनी, बहु सम्यक्। धन्यवादः। अस्तु, काव्या महोदय। मम कथा अपि किञ्चित् सिमिलर् अस्ति। किञ्चित् समानमस्ति, परन्तु कृपया वदतु। किञ्चित् लम्बिका अपि अस्ति, कृपया टॉलरेट् करोतु। कोऽपि बाधा नास्ति। चिन्ता मास्तु, सम्यक् अस्ति। आम्, प्रारम्भं करोमि। एकवैशाखस्य मध्याह्नकालः। तद्दिनं भानुवासरः आसीत्। अहं मम मातुल्यस्य गृहे एव मध्याह्नभोजनं कर्तुं निश्चितवती। सः अपि बहुवारं माम् आह्वानितवान्। कार्यस्य कारणेन गन्तुं न शक्तवती। तद्दिनं सर्वं कार्यं शीघ्रं कृत्वा गच्छन्ती आसीत्। बस् यानेन गच्छामि इति चिन्तयित्वा बस् स्थानं गतवती। वैशाखेऽपि इतोपि उष्णं न आसीत्। वातावरणं योग्यम् आसीत्। बस् स्थानस्य आसन्दे उपविष्टवती। बस् यानार्थं प्रतीक्षमाणा आसीत्। तदनन्तरम् एकः वृद्धः आगतवान्। मम वामे उपविश्य 201 बस् अत्र आगच्छति वा इति पृष्टवान्। आम् महोदयः इति अहम् उक्तवती। सः अपि तस्य बस् यानार्थं प्रतीक्षां कृतवान्। किञ्चित् कालानन्तरम् एकं बस् यानम् आगतं। 201 एव। वृद्धः धावित्वा बस् यानं प्रविष्टवान्, किन्तु तस्य कृष्णवर्णस्य स्यूतं तत्र एव विस्मृतवान्। अहं तत् दृष्ट्वा, महोदय, भवतः स्यूतम् इति उच्चैः उक्तवती, किन्तु सः न श्रुतवान्। बस् यानमपि गतम्। अहं किं करणीयम् इति चिन्तयित्वा तत्र एव उपविष्टवती। अनन्तरं सङ्कोचेन तस्य स्यूतम् उद्घाटितवती। स्यूते बहूनि पत्राणि आसन्। एकं छायाचित्रमपि आसीत्। वृद्धः तथा तस्य पत्नी। सुन्दरं चित्रं। तौ परस्परं दृष्ट्वा मन्दं हसन्तौ। तयोः नेत्रयोः प्रेमपूर्णं मौनं हास्यं दृश्यते स्म। छायाचित्रस्य पृष्ठभागे राधाकृष्णयोः चित्रं। सुन्दरं, रमणीयम्। अहं मग्ना अभवत्। चित्रं दृष्ट्वा अहं मम कार्यम् एव विस्मृतवती। हठात् चेतनं प्राप्तवती। अहं मन्दं स्मितवती। पुनः स्यूते अन्वेषणं कृतवती। एका लघुपत्रिका प्राप्ता। तत्र एकं दूरवाणीसङ्ख्याम् आसीत्। अहं तां सङ्ख्यां प्रति दूरवाणीं कृतवती। एकः युवकः हरिः ओम् इति उक्तवान्। अहं सर्वं कथं तस्मै उक्तवती। सः उक्तवान्,
अहो सः मम पितामहः, तत् तस्य स्यूतम् एव। सः किञ्चित् विस्मरति। क्षम्यताम्, अहं समीपे एव वसामि। इदानीमेव आगत्य स्यूतं स्वीकरोमि। किञ्चित् कालः गतः। एकः युवकः धावित्वा मम समीपम् आगतवान्। अहमेव दूरवाण्याम् उक्तवान्, एषः मम पितामहस्य स्यूतः, धन्यवादः इति उक्तवान्। तस्मिन्नेव काले एकं बस् यानमपि आगतम्। तत्रतः वृद्धः आगतवान्। आवां दृष्ट्वा स्मितवान्। अहो, अहं मम स्यूतं विस्मृत्वा गतवान्, अतः पुनरेकवारं तत्रतः बस् यानं स्वीकृत्य इदानीम् अत्र आगतवान्। त्वं बहु धन्यवादः इति उक्त्वा स्यूतं स्वीकृतवान्। तस्य पौत्रः पृष्टवान्, तात, किमर्थं बहु विस्मरति? अस्मिन् स्यूते किम् अस्ति? भवतः औषधानि सन्ति वा? वृद्धः उक्तवान्, अस्मिन् स्यूते तव पितामहैः मया सह मिलित्वा कृतम् अन्तिमं छायाचित्रं तथा सा मया लिखितानि पत्राणि सन्ति। आम्, एतानि एव मम औषधानि। अहं मम मनसि चिन्तितवती, कियत् रम्यः अयं दिवसः इति। तावत्। बहु सम्यक्। बहु सम्यक्। धन्यवादः। धन्योऽस्मि काव्या महोदय, धन्योऽस्मि नमिता महोदय। अधुना अग्रे गच्छामः। वर्षिता महोदयाः कथा। ओह, धन्यवादः महोदय। हा, अस्ति मगधदेशे फुल्लोत्पल नाम सरः। तत्र सङ्कटविकटौ हंसौ निवसतः। कम्बुग्रीवनामकः तयोः मित्रमेकः कूर्मः अपि तत्रैव प्रतिवसति स्म। मगधदेशे एकः सरः आसीत्। तत् सरस्य नाम फुल्लोत्पल इति। तत्र हरि ओम् महोदय, वदतु। कोऽपि आगच्छति, एकनिमिषम् अहं अस्तु। तत्र द्वौ हंसौ स्तः। तयोः नामाः एवं सङ्कट विकट इति। तयोः मित्रम् एकः आसीत्, तस्य नामः कम्बुग्रीव इति। कम्बुग्रीवः इति एकः कूर्मः। ते त्रीणि एतत् फुल्लोत्पल नाम सरे एव वसन्ति स्म। एकदा धीवराः तत्र आगच्छन्। धीवराः इत्युक्ते फिशर्मेन्। ते अकथयन्, वयं श्वः मत्स्यकूर्मादीनि मारिष्यामः इति। एतत् श्रुत्वा कूर्मः अवदत्, मित्रे, किं युवाभ्यां धीवराणां वार्तां श्रुता? अधुना किम् अहं करोमि इति। कूर्मः वेगेन कुत्रापि गन्तुं न शक्यते किल, तथैव सः बहु भीतः अभवत्। तदनन्तरं हंसौ अवदतां, प्रातः यद् उचितं तत् कर्तव्यम्। Will do whatever it is possible in the morning. कूर्मः अवदत्, मैवं तद् यथा अहम् अन्यं हृदं गच्छामि तथा कुरुतम्। हंसो अवदताम्, आवां किं करवाम? कूर्मः अवदत्, अहं युवाभ्यां सह आकाशमार्गेण अन्यत्र गन्तुम् इच्छामि इति। इमेजिन् करोतु। अस्तु। अन्यत् हृदम् इत्युक्ते लेक्। अन्यत् हृदं गच्छामः, तथा एकम् उपायं करोतु इति कूर्मः अवदत्। हंसौ अवदताम्,
What is the plan? Kachchapah vadati. Yuvam काष्ठदण्डम् एकं चञ्च्वा धारयताम्. You both keep a stick in your mouth. अहं काष्ठदण्डमध्ये अवलम्ब्य युवयोः पक्षबलेन सुखेन गमिष्यामि. So it says you people both hold it. I'll hold that stick and aram se you both will fly and I'll swing or I'll hang to that stick and come along with you both. Hamso katayatam. Sambhavati एषः उपायः. It is possible. किन्तु अत्र एकः अपायोऽपि वर्तते. There is a problem in this. आवाभ्यां नियमानं त्वाम् अवलोक्य जनाः किञ्चित् वदिष्यन्ति एव. Obviously people will say, seeing you when we both are holding that, यदि त्वम् उत्तरं दास्यसि तदा तव मरणं निश्चितम्. If you answer to them, you will die. Because एतत् कूर्मः तस्य मुखेन अथवा तस्य वदनेन एव तत् काष्ठदण्डं गृह्णातुं शक्नोति. नो चेत् काष्ठदण्डेन तत् अवलम्ब्य गन्तुं न शक्यते. यदि तत् उत्तरं दास्यति तत् समये मुखम् उद्घाटयति तदा अवलम्बनं गमिष्यति एव. अतः त्वम् अत्रैव वस इति तौ हंसौ अवदताम्. तत् श्रुत्वा क्रुद्धः कूर्मः अवदत्, किमहं मूर्खः? उत्तरं न दास्यामि, किञ्चिदपि न वदिष्यामि. अतः अहं यथा वदामि तथा युवां कुरुतम्. What do you think? I am a fool? I'll not say anything. I'll not even open my mouth. Whatever I say, you people do it. It says with all the anger. तदनन्तरम् एवं काष्ठदण्डे लम्बमानं कूर्मां पौराः अपश्यन्. पश्चात् अधावन् अवदञ्च, अहो महदाश्चर्यं, हंसाभ्यां सह कूर्मोऽपि उड्डीयते. कश्चित् वदति, यद्ययं कूर्मः कथमपि निपतति तदा अत्रैव पक्त्वा खादिष्यामि. अपरः अवदत्, सरस्तीरे दग्ध्वा खादिष्यामि. अन्यः कथयत्, गृहं नीत्वा भक्षयिष्यामि इति. तेषां तद्वचनं श्रुत्वा कूर्मः क्रुद्धः जातः. मित्राभ्यां दत्तं वचनं विस्मृत्य सः वदत्, यूयं भस्म खादत. तत्क्षणमेव कूर्मः दण्डात् भूमौ पतितः, पौरैः सह मारितः. अत एवोक्तं, सुहृदां हितकामानां वाक्यं यो नाभिनन्दति स कूर्म इव दुर्बुद्धि काष्ठात् भ्रष्टो विनश्यति इति. धन्योस्मि वर्षिता महोदय. धन्यवादः वरुण महोदय. अस्तु, श्रीकान्त् महोदय, भवान् अधुना वक्तुं शक्नोति वा? किमर्थम् इत्युक्ते स्पर्धाविषये वयं एकमेकं कृत्वा प्रयासं कुर्मः. भवान् अधुना भवतः कथा अधुना वक्तुं शक्नोति वा? समयमस्ति. स्क्रीन् शेर् कृतवन्तः? भवान् स्क्रीन् शेर् कर्तुम् इच्छति वा? एतत् नो चेत् लैप्टाप् मध्ये केवलं पठनमेव करोतु. पठनमेव, ओके.
एतत् कथायाः टाइटल किं शीर्षकं भवति? शीर्षिका वा? शीर्षिका इस् प्रिफेस् और टाइटल? नाम, कथायाः नाम। कथा टाइटल ओके. शीर्षिका इस् फैन्. ओके. कथायाः शीर्षिका उपस्त्री इति. अहम् एतत् 20 एक्साक्ट् सेण्टेन्सेस् एव कृतवान् बिकास् एतत् मनसि ऐडिया आसीत्. द्वौ त्रीणि ऐडियास् कम्बैन् कृतवन्तः. ओ अस्तु. लास्ट् मोमेण्ट् करणार्थम् एतत् प्रयोगं विचित्रं त्वां विचित्रं सम्भवं. यु मैट् फील् वियर्ड्. व्हाट इस् दिस्? टू सिली or something. Anyway, उपस्त्री. So I'll read. I have etat 20 sentences. That was a requirement, no? तावदेव महोदय. एतत् compound sentences किं वदति संस्कृतमध्ये? Or complex sentences? Everything is compound in Sanskritam. We do the padacheda. Everything is combined. Exactly. सन्धिरिक्त वाक्यानि अहं न चूस् कृतवान्. सन्धिरिक्त और न स्वीकृतवान्. एतत् whatever simple sentences एव try कृतवान्. सरलसंस्कृतमेव उपयोगं कृतवान्. It is somewhat similar to how I write in English also. I try to keep it in present tense. कर्तरि प्रयोगे what is present? I forgot what is present tense. वर्तमानकाले simple active voice iti that is kartari, I guess. Kartari is karmani is passive voice. Yes. Kartari prayoge I am try कृतवान्. Dictionary सह yoga किञ्चित् उपयोगं कृतवान्, पूर्णं न यूस् कृतवान्. ओके. शीर्षिका उपस्त्री. सर्वे अपि एतत् किं they know the premise, right? Everybody knows the premise. The contest premise, the challenge. तदर्थमेव अहं पुनः अस्मिन् पुटे प्रेषितवान्. Superb. Okay. So उपस्त्री. सहसा मम मुखस्य उपरि किमपि चिपचिपम् अवतरति यदा अहं लोकयानस्य प्रस्थानं पश्यन् अस्मि. So there's something dirty. Translate कृतवन्तः or just? You can translate also. I think it will be helpful. So the bus has passed. In the previous, the bus has passed. The bag is left behind. So I am continuing from there. So something dirty and sticky balls on my face, and it's a banana peel, leftover banana peel that is thrown from the as I'm looking at the bus. कश्चन कदलीफलस्य अवशिष्टं चर्म किडकीतः. I don't know why it. I think that is the translate, not किडकीतः. एतत् कचारकुण्डे, I think. Anyway, from the window, कश्चन कदलीफलस्य अवशिष्टं चर्म किडकीतः बहिः क्षिप्तवान्. So someone has thrown the leftover banana peel from the bus while I'm looking in the direction of the bus. मम जलपुटस्य उपयोगेन मुखं शोधयित्वा कदलीफलं कचारकुण्डे, sorry, dustbin. I don't know what window is in Sanskrit. Anyway, वातायनं वा window? वातायनं. Oh, वातायनं. Okay. Okay. Interesting. मम एतत् so मम जलपुटस्य उपयोगेन मुखं शोधयित्वा कदलीफलं कचारकुण्डे क्षिपित्वा आकाशं पश्यामि. So I clean my face with the water bottle I have, and I throw the peel in the dustbin, and I'm pondering what to do. It does not translate. Akasham pashyami is weird, but anyway, I wanted to say that I was pondering. I was thinking what to do next. चिन्तामग्नः. चिन्तामग्नः आसीत्.
मेघाः समागच्छन्ति, the clouds are gathering. वातावरणं परिवर्तितः अस्ति, सम्भवतः वर्षा भवेत्. It is possible that it may rain, so the weather is changing. आकाशं प्रति प्रेक्षमाणे एकः वेधकः शब्दः मां स्तब्धं करोति. So while I'm still looking at the sky, looking at the clouds, a sudden shrieking sound comes and it paralyzes me. The bus is here, 201, but it's not 201. अहं तस्मै पुटं लोकयानम् आगतम्, ओके 201 न आगतं, परन्तु अहं तस्मै पुटं वितरितुं निश्चयं करोमि. That is when I decide I will return the bag. Manaswaraha, I don't know what is mind. I wanted to say mind voice. मनस्वरः मां वदति यत् मम शेषदिनस्य कृते महत्वपूर्णं किमपि नास्ति. Mind voice tells me that I don't have anything critical or important for the rest of the day anyway. So अहं प्रबन्धकः अस्मि, so I am a manager. त्वामेव एतत् inspiration. अहं प्रबन्धकः अस्मि. He is thinking to himself, thinking aloud. कार्यालये कार्यं कर्तुम् अन्येभ्यः प्रतिनिधीकरणं कर्तुं शक्नोमि. I am a manager now, so I can opt to delegate some work to others. So with that pride, so to give out orders to others, chakri karomi. So to give out to hand out orders, I put a chakri, I think is the phone, a telephone, sorry, what a mobile, sorry. So I take out my phone, and that is when the 201 bus arrives. कार्यालये कोऽपि माम् एतत् उत्तमम् उन्मत्तं न श्रुतवान्, अहं मनसि विहसामि. So nobody has expects that I will be dishing out orders. They are hearing it, probably hearing me in such a commanding way for the first time. So I'm enjoying, how do you say, I'm chuckling at myself, sort of, that I am handing out orders to them. So he is thinking that the people in the office will be amused. अन्तिमविरामस्य चीटिका क्रीत्वा, so पुरातनम् अन्वेषयामि. वातायन समीपे उपविष्टः. I have used Vatayana now after the dictionary. So I take the ticket to the last bus stop and Puratanam Anveshayam. I've sort of adjectified him or something, or objectified him, sorry. I've labeled him as a Puratanam, that old man as a Puratanam. I'll find that guy and I sit by the window to search for him. Though 2 stops have passed and he's still nowhere to be found. द्वौ विरामौ लङ्घितौ अधुना यावत् सः कुत्रापि न लभ्यते. So he's not to be found. I'm sitting by the window. लोकयाने कोलाहलः अस्ति सहसा. Suddenly there's a fight in the bus. So I step in. अहं युद्धं निवारयितुं हस्तक्षेपं करोमि. I physically step in to stop the fight. ग्राहकः इच्छति, one of the riders in the bus, ग्राहकः इच्छति यत् कंडक्टरः हिंदी भाषाम् अवगत्य चीटिका निर्गन्तुं शक्नोति. One of the consumers says, I will speak only Hindi, give me the ticket. And so that's why there's a fight. वृद्धः, while I'm solving this, understood I guess, वृद्धः अग्रिमविरामस्थाने सम्मिलितः भवति. So while this fight is happening, while I am interfering, trying to stop it, the old man has gotten inside the bus and is sitting where I am sitting. अहं स्तब्धः अस्मि यथा सः वदति. अहं भार्यायाः कृते शाकं विस्मरामि, परन्तु एतत् दूरतरं बहुमूल्यं यतः अहं मम उपपत्न्यै महत् उपहारं न विस्मरिष्यामि. So the old man is sitting in my place and he says, I may forget bringing vegetables to the home to my wife, but I will not forget the costly gift that I gave to my mistress. So I've returned. What is the word for mistress? Upastri was one of the dictionary. Okay.
Parastri is also Vibhakta. Astu. That's all. Dhanyasmi Mahoday. Yeah. Thank you for participating. Seema Mahoday? आम् पठामि वा? आम् आम् 5 निमिषम्. अस्तु आरम्भं करोमि वा? अद्य वर्षा ऋतुः इति विषये संस्कृते निबन्धः। वर्षा इति ऋतुषु तृतीयः। श्रावण भाद्रपादयोः मासयोः अयं ऋतुः भवति। वर्षा ऋतुः ग्रीष्मात् अनन्तरम् आगच्छति। अस्मिन् ऋतौ सर्वत्र वृष्टिः भवति। अस्मिन् ऋतौ प्रकृतिः विविधानि रूपाणि धारयति। आकाशे कृष्णमेघाः भवन्ति। अस्मिन् ऋतौ कदाचित् इन्द्रधनुः अपि दृश्यते। अस्मिन् ऋतौ दृश्यम् अतीव रमणीयं भवति। वर्षायाः सर्वत्र वर्षाः पादपाः च हरिताः भवन्ति। बहुविधानि पुष्पाणि विकसन्ति। वृक्षेषु चातकाः कूजन्ति। वनेषु मयूराः आनन्देन नृत्यन्ति। मण्डुकाः इत्यस्ततः कूर्दन्ति। बालकेभ्यः जनेभ्यः च वर्षायां स्थातुं रोचते। बालकाः जले कर्जनकाः स्थापयन्ति। कर्जनौकाः स्थापयन्ति। पेपर बोट्स। कर्जनौकाः स्थापयन्ति। सीमा महोदय प्रायशः किञ्चित् ध्वनि समीचीनं नास्ति। अद्य श्रूयते वा सम्यक्तया? अधुना सम्यक्तया श्रूयते। अस्तु। बालकेभ्यः जनेभ्यः च वर्षायां स्थातुं रोचते। बालकाः जले कर्जनौकाः स्थापयन्ति। ताः दृष्ट्वा ते आनन्दन्ति। वर्षायाः आगमनेन कृषिवलाः महानन्दम् अनुभवन्ति। वर्षा ऋतोः कारणात् क्षेत्राणि सस्यपूर्णानि जातानि। वर्षायाः जलं सर्वेभ्यः कार्येभ्यः उपयुक्तम्। अतः अयं ऋतुः मनुष्येभ्यः अतीव महत्वपूर्णम्। वर्षा ऋतुः मह्यम् अतीव रोचते। तावदेव। धन्यस्मि महोदय। अस्तु अधुना प्रहेलिका अस्ति। न तस्यादिः न तस्यान्तः मध्ये यः तस्य तिष्ठति। तव अपि अस्ति मम अपि अस्ति यदि जानासि तद्वत्। Nayanam. Oh, wow, that is fast. Yes. This is a Pravesha book. Huh? Oh, it's This a is a Pravesha book. I should be more careful next time. Yeah. तस्यादिः न तस्यान्तः न मध्ये य नयन। सम्यक्। Okay, next time उत्तरमपि अस्ति। तत्रैव उत्तरमपि अस्ति अद। न, I removed it just now. अस्तु अग्रिमवासरे अहं किञ्चित् अन्य प्रहेलिका प्रेषयामि। अस्तु तर्हि अत्रैव स्थापयामः वा? अग्रिमशनिवासरे क्षम्यतां सम्भाषणाभ्यासः अस्ति। 5 निमिषानि एव सन्ति, परन्तु यदि किञ्चित् समयः अस्ति चेत् वयं 9 वादनस्य अनन्तरं पर्यन्तं न तस्य अनन्तरमपि किञ्चित् सम्भाषणं कर्तुं शक्नुमः। यदि भवान् अथवा भवती एकमासपर्यन्तं देशस्य प्रधानमन्त्री भवितुम् अर्हति,
यत्र कार्यविधि न्यायप्रक्रियाः सर्वं परिवर्तं भवति किं किं करोति? अवगतं वा? अवगतं, परन्तु कोऽपि चिन्ता नास्ति, चिन्तनं नास्ति। ओ, अहम् एकनिमिषं ददामि. I'll tell in English. Okay, we'll try to do the translation. Okay, I know, I'll try in Sanskrit, but it will be mixed with English. Aham pratamaha Sanskritam bhasham compulsory karomi. अनिवार्यं तत् अनिवार्यम्. अहं पुनः एलेक्शन् मध्ये वोट् करोमि. वोट् इत्युक्ते मतदानं ददामि. अहमपि संस्कृतं बहु आवश्यकमस्ति. अस्तु अस्तु. इदानीं शालामध्ये प्रथमभाषा संस्कृतमेव नास्ति. कुत्र? गवर्नमेंट स्कूल्स मध्ये, एडेड स्कूल्स मध्ये, सर्वत्र. एवं वा? सीबीएसई मध्ये एव संस्कृतम् अस्ति वा? सर्कारी शाला मध्ये, सर्वकारशालायां आवश्यकम् अस्ति चेत् तृतीयभाषा संस्कृतं चिनुतुं शक्यते, परन्तु प्रथमभाषा संस्कृतमेव नास्ति अद्य एतत् संवत्सरे. बहु विषादनीय विषयम्. ICSE मध्ये अपि ICSE मध्ये अपि संस्कृत विषयं क्लोज कृतवन्तः. इदानीं आर्किड्स् मध्ये मुख्यतः. अन्यत् कुत्र कुत्र बहु स्ट्रांग संस्कृत शिक्षकः सन्ति, तत्र सम्यक् प्रचलन्ति, परन्तु ICSE मध्ये कोऽपि पॉलिटिक्स् एतत् सर्वं प्रचलित्वा ते बहिः गच्छति, तत्र संस्कृतं क्लोज भविष्यति. परन्तु अद्यतनकाले संस्कृत अध्यापकाः अपि नास्ति खलु सर्वत्र? बहु स्वल्पमेव. सेकेंड टास्क. द्वितीय. अग्रे गच्छामः. इतिहासं restructure, what to do? पुनरावृत्ति. What are you restructuring? Sorry. Itihasam. No, wait. It is not itihasam, Mahoday. It is charitram. Bharata charitram. Itihasam ityukte Mahabharatam, Ramayanam. Okay. परन्तु अनुवाद कारणेन वयं सर्वं इतिहासम् इति चरित्रं. भारतचरित्रं पुनरावर्तनं करोमि. नमिता महोदय किञ्चित् वक्तुम् इच्छति. म्यूट् मध्ये भवती म्यूट् मध्ये अस्ति. अहं वातावरणं स्वच्छं करोमि. स्वच्छं मोर क्लीन्. अधिक स्वच्छं करोमि. अहं रेन् वाटर् हार्वेस्टिंग अथवा भूजल निर्वहणार्थं बहु महारस्ताः मेन रोड्स अथवा नेशनल हाईवे मध्ये डिवैडर अस्ति किल, तन्मध्ये किञ्चित् कुत्र कुत्र भूमिः अस्ति, तत्र सर्वं जलं मध्यभागे चिक्क no, I'll try to plant small plants in between two roads.
सस्यानि स्थापयित्वा अन्तर्जलम् अथवा भू अन्तर्जल निर्वहणार्थं प्रयत्नं करिष्यामि. अस्तु. I think divided you can say पाटकः. I think from what I'm seeing पाटकः or विच्छेदकः. विच्छेदकः. In one of the classes, Patha one was vichedaka. talking about retrieval. She said we'll put that for that. No, she was talking about. Remember? Which one? Manaja, no, her name is. She was talking about putting those plants with herb with roots. She said, you remember? अहं विस्मृतवान् प्रायशः. कुत्र कुत्र रिफारेस्टेशन् आवश्यकमस्ति तत्र बहु उपयुक्त इंडिक प्लांट्स अथवा लोकल प्लांट्स स्थापयामि. क्षेत्रीय अथवा देशीय सस्यानि के भविष्यत्काले बृहत् वृक्षाः भविष्यति तानि सस्यानि स्थापयिष्यामि. सम्यक् महोदय. धन्यवादः. काव्या महोदय. अहम् एतत् किञ्चित् कांट्रोवर्शियल् किन्तु अहम् एतत् एव करोमि. अहं प्रथमे रिजर्वेशन् कैन्सल् करोमि. ओ आरक्षणं निष्कासयामि. अहं योग्यतानुसारं किमपि कालेज् सीट्स् किमपि कार्याणि मध्ये अपि कार्यं प्राप्तुं योग्यतेन एव भवितुम् अहं करिष्यामि. तथा अहं संस्कृतं राष्ट्रीयभाषा कर्तुमपि इच्छामि. एतत् करोति चेत् मराठास् एंड कन्नडिगास् वोंट फाइट एनीमोर. सत्यं. No, it's actually there are too many proofs that says that in previous India, like in past times, people were united only because of Sanskrit, especially in the literature or something. People were united in the reason of Sanskrit, and even most of the teachings are in Sanskrit. Adhuna Sanskrit all of them met everywhere, no? People from different parts of the country never had English, but they could communicate only because of Sanskrit. सत्यं. सर्वे जनाः काश्मीरमेव गतवन्तः स्नातक पदवी कृते. सत्यं. महोदय एतत् यूट्यूब् मध्ये न जानाति किल? कोऽपि बाधा नास्ति. यूट्यूब् मध्ये अस्ति. यदि न इच्छति चेत् अहं निष्कासयामि. Nothing controversial about it's her opinion. It's her opinion. No, I'm saying if you want to upload it or not, I'm just asking. So if you're not comfortable, I will edit that part out and upload. So tell me if you're not comfortable. What is he going to say so controversial? Tell us first that. No. I meant in general. If you're not comfortable, tell me. I will always edit out any part which is not approved. No worries. And one more thing is I don't enable AI or subtitles, so the algorithm is not going to find this. Don't worry. अस्तु. श्रीकांत महोदय, भवान् यदि प्रधानमन्त्री एकमास पर्यन्तं स्ववाहनं प्रैवेट् वेहिकल्स् पूर्णं बैन् करोमि. In the next president who comes is not allowed to introduce cars at all. Also बस् यानमेव अथवा रेल यानम् अथवा मेट्रो यानम्. Everyone will go by 201. No scope. But you should be making then you should be making private vehicles government vehicles very available to people. अधिक बस् यानाः सर्वकारवाहनानि आवश्यकं भविष्यति. First from banning and then maybe
No, ulta. You should first make the buses available. Yeah, that is impossible in a city like Bangalore. No, that's Next time. otherwise No, they'll no, kill no, you. Yeah, I will first kill. एतत् किं भवति एतत् कार्य when people lose their job, maybe they'll wake up. So as far as transportation is concerned, that is the reality anyway. So maybe that is essential. अस्तु, तर्हि अत्रैव स्थापयामः वा अथवा अन्य कोऽपि पुनः वक्तुम् इच्छति वा? नमिता महोदय, क्षम्यताम्। अन्तिम कार्यक्रमस्य अन्तिमे आगतवन्तः किल? भवान् स्वपरिचयं ददाति वा? न, विना सः न दत्तवान्। सः प्रथमवारमेव आगतवान्, अहमपि न जानामि सः। नो भवान्, यू। अहं वा? मम परिचयं वा? अस्तु। अहं जयनगरे वसामि। अहम् एक्सेंचर् संस्थायां प्रबन्धकविश्लेषकः अस्मि। प्रबन्धकविश्लेषकः इत्युक्ते मैनेजमेंट कंसल्टेंट, अर्थात् अहं पीपीटी पुटे रचयामि। अहं MA संस्कृतं MIT IITS पुणे मध्ये मया कृतम्। अहं सम्यक् खलु किमर्थं अहम् आरम्भं कृतवान् इत्युक्ते मालती महोदय सः गतवती, सा एकदिनम् उक्तवती सर्वत्र बेसिक् लेवल् एव अस्ति, परन्तु यदि किञ्चित् अधिकं वार्तालापं कर्तुं यदि कोऽपि इच्छति चेत् या अथवा किञ्चित् हास्यकाररूपेण किञ्चित् सम्भाषणं कर्तुम् इच्छन्ति चेत् तद् नास्ति इति, अतः सम्यक् खलु रूपेण आरम्भं कृतवान्। धन्यवादः। अहम् अपि स्पर्धा अस्ति खलु, प्रथमवारमेव कृतवान्। अहं पुनः 1-2 मासान् अनन्तरं पुनः अहम् अन्य स्पर्धा पुनः रचयामि अवश्यमेव। सम्यक्। अस्तु, अग्रिमशनिवासरे अहं तिरुचेन्दूर् नगरे अस्मि, अतः अहं चालकपदवी स्वीकर्तुं न शक्नोमि। यदि अन्य कोऽपि चालकः रूपेण आगन्तुम् इच्छति चेत् कृपया वदतु, अथवा नो चेत् अग्रिमशनिवासरे सम्यक् खलु नास्ति, 9th August अग्रिमसमूहः भविष्यति। अस्तु, गणेशचतुर्थी अनन्तरदिनम्। अस्तु, अर्थात् ये वीडियो रचयितुं शक्नोति कृपया मां प्रति ददातु। अहं वीडियो एडिटिंग इत्युक्ते किं, वीडियो एडिटिंग करोमि। अस्तु, शुभरात्रि। शुभरात्रिः। राम राम।